श्री गणपति अथर्वशीर्षम्। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मसि नित्यं ऋतं वच्मि सत्यं वच्मि औ त्वं माम् औ वक्तारम् औ श्रोतारम् औ दातारम् अवधातारम् अवानुचानमवशिष्यम् औ पश्चातात् औ पुरस्तात् अवोत्तरातात् औ दक्षिणातात् औ चोद्धरातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्त्व तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्यपदानि त्वं गुणात्रयातीतः त्वं वस्तात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोऽहं गणादिं पूर्वमुच्चार्य वर्णादिस्तदन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्त्वमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार चायन्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः शेषा गणेशविद्या गणकऋषिः निश्चय गायन्ति छन्दः गणपतिर्देवता। ॐ गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशं कुसुमधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगिं योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः। एतत् अथर्वशीर्षं योधिते स ब्रह्मा भूयाय कल्पते स सर्वविघ्नैर्बाध्यते स सर्वत्र सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायं धियानो दिवसकृतं पापं नाश्यति प्रातर्धियानो रात्रिकृतं पापं नाश्यति सायं प्रातः प्रयुज्यानो पापो पापो भवति सर्वत्राधियानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षं शिष्याय न देयं यो यदि मोहादास्यति स पापीयान् भवति सहस्रावर्तनाद्यं यं काममधीते तं तमनेन साध्येत् अनेन गणपतिं भीषिचयति स वाग्मवी भवति चतुर्थया मन्प्रसन् जपति स विद्यावान् भवति इत्यथर्वणवाक्यं ब्रह्माध्यावरणं विद्यान् बिभेति कदाचनेति यो दुर्वान् कुरैर्जति स वैष्णवोपमो भवति यो लाजैर्जति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलं प्राप्नोति यः सायस्मृतिर्यजति स सर्वं लभते स सर्वं लभते। अष्टो ब्राह्मणान् सम्यक् ग्रहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमा सन्निधो वा जपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद्वति स सर्वविद्वति य एवं वेद इत्युपनिषत्। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मसि नित्यं ऋतं वच्मि सत्यं वच्मि औ त्वं मां
औ वक्तारम् औ श्रोतारम् औ दातारम् अवधातारम् अवानुचानमवशिष्यम् औ पश्चातात् औ पुरस्तात् अवोत्तरातात् औ दक्षिणातात् औ चोद्धरातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वं आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्प्रतिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्यपदानि त्वं गुणात्रयातीतः त्वं वस्तात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोऽहं गणादिं पूर्वमुच्चार्य वर्णादिस्तदन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्त्वमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारचायन्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः शेषा गणेशविद्या गणऋषिः निश्चय गायन्ति छन्दः गणपतिर्देवता। ॐ गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशं कुसुमधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगिं योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः। एतत् अथर्वशीर्षं योधिते स ब्रह्मा भूयाय कल्पते स सर्वविघ्नैर्बाध्यते स सर्वत्र सुखमेधते स पञ्चमहापापात् प्रमुच्यते। सायं धियानो दिवसकृतं पापं नाश्यति प्रातर्धियानो रात्रिकृतं पापं नाश्यति सायं प्रातः प्रयुज्यानो पापो पापो भवति सर्वत्राधियानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षं शिष्याय न देयं यो यदि मोहादास्यति स पापीयान् भवति। सहस्रावर्तनाद्यं यं काममधीते तं तमनेन साध्येत् अनेन गणपतिं भीषिचयति स वाग्मवी भवति। चतुर्थया मन्प्रसन् जपति स विद्यावान् भवति इत्यथर्वणवाक्यं। ब्रह्माध्यावरणं विद्यान् बिभेति कदाचनेति यो दुर्वान् कुरैर्जति स वैष्णवोपमो भवति। यो लाजैर्जति स यशोवान् भवति स मेधावान् भवति। यो मोदकसहस्रेण यजति स वाञ्छितफलं प्राप्नोति। यः सायसमृद्धिर्यजति स सर्वं लभते स सर्वं लभते। अष्टो ब्राह्मणान् सम्यक् ग्रहयित्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्यां प्रतिमा सन्निधो वा जपत्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद्वति स सर्वविद्वति य एवं वेद इत्युपनिषत्। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मसि नित्यं ऋतं वच्मि सत्यं वच्मि औ त्वं माम् औ वक्तारम् औ श्रोतारम् औ दातारम् अवधातारम् अवानुचानमवशिष्यम् औ पश्चातात् औ पुरस्तात् अवोत्तरातात् औ दक्षिणातात् औ चोद्धरातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः
त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्त्वतिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्यपदानि त्वं गुणात्रयातीतः त्वं वस्तात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोऽहं गणादिं पूर्वमुच्चार्य वर्णादिस्तदन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तुमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार चायन्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः शेषा गणेशविद्या गणकऋषिः निश्चय गायन्ति छन्दः गणपतिर्देवता ॐ गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशं कुसुमधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगिं योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः एतत् अथर्वशीर्षं योधिते स ब्रह्मा भूयाय कल्पते स सर्वविघ्नैर्बाध्यते स सर्वत्र सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायं धियानो दिवसकृतं पापं नाश्यति प्रातर्धियानो रात्रिकृतं पापं नाश्यति सायं प्रातः प्रयुज्यानो पापो भवति सर्वत्राधियानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इदम् अथर्वशीर्षं शिष्याय न देयं यो यदि मोहादास्यति स पापीयान् भवति सहस्रावर्तनाद्यं यं काममधीते तं तमनेन साध्येत् अनेन गणपतिं भीषिचयति स वाग्मवी भवति चतुर्थया मन्प्रसन् जपति स विद्यावान् भवति इत्यथर्वणवाक्यं ब्रह्माध्यावरणं विद्यान् बिभेति कदाचनेति यो दुर्वान् कुरैर्जति स वैष्णवोपमो भवति यो लाजैर्जति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलं प्राप्नोति यः सायस्मृतिर्यजति स सर्वं लभते स सर्वं लभते अष्टो ब्राह्मणान् सम्यक् ग्रहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधो वा जपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद्वति य एवं वेद इत्युपनिषत्। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मसि नित्यं ऋतं वच्मि सत्यं वच्मि औ त्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोद्धरातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्त्वतिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्यपदानि
त्वं गुणात्रयातीतः त्वं वस्तात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोऽहं गणादिं पूर्वमुच्चार्य वर्णादिस्तदन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्त्वमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार चायन्त्यरूपं बिन्दोरुत्तररूपं नादः सन्धानं संहिता संधिः शेषा गणेशविद्या गणकऋषिः निश्चय गायन्ति छन्दः गणपतिर्देवता ॐ गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशं कुसुमधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगिं योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः। एतत् अथर्वशीर्षं योधिते स ब्रह्मा भूयाय कल्पते स सर्वविघ्नैर्बाध्यते स सर्वत्र सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायं धियानो दिवसकृतं पापं नाश्यति प्रातर्धियानो रात्रिकृतं पापं नाश्यति सायं प्रातः प्रयुज्यानो पापो पापो भवति सर्वत्राधियानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षं शिष्याय न देयं यो यदि मोहादास्यति स पापीयान् भवति सहस्रावर्तनाद्यं यं काममधीते तं तमनेन साध्येत् अनेन गणपतिं भीषिचयति स वाग्मवी भवति चतुर्थया मनप्रसन्न जपति स विद्यावान् भवति इत्यथर्वणवाक्यं ब्रह्माध्यावरणं विद्यान् बिभेति कदाचनेति यो दुर्वान् कुरैर्जति स वैष्णवोपमो भवति यो लाजैर्जति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलं प्राप्नोति यः सायसमृद्धिर्यजति स सर्वं लभते स सर्वं लभते। अष्टो ब्राह्मणान् सम्यक् ग्रहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमा सन्निधो वा जपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद्वति स सर्वविद्वति य एवं वेद इत्युपनिषत्। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मसि नित्यं ऋतं वच्मि सत्यं वच्मि औ त्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोद्धरातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वं तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्यपदानि त्वं गुणात्रयातीतः त्वं वस्तात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः
स्वरोहम प्रणादिं पूर्वमुच्चार्य वर्णादिस्तदन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तुमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारचायन्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता संधिः शेषा गणेशविद्या गणकऋषिः निश्चय गायन्ति छन्दः गणपतिर्देवता। ॐ गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशं कुसुमधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगिं योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः। एतत् अथर्वशीर्षं योधिते स ब्रह्मा भूयाय कल्पते स सर्वविघ्नैर्बाध्यते स सर्वत्र सुखमेधते स पञ्चमहापापात् प्रमुच्यते। सायं धियानो दिवसकृतं पापं नाश्यति प्रातर्धियानो रात्रिकृतं पापं नाश्यति। सायं प्रातः प्रयुज्यानो पापो पापो भवति सर्वत्राधियानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षं शिष्याय न देयं यो यदि मोहादास्यति स पापीयान् भवति। सहस्रावर्तनाद्यं यं काममधीते तं तमनेन साध्येत् अनेन गणपतिं भीषिचयति स वाग्मवी भवति। चतुर्थया मन्प्रसन्न जपति स विद्यावान् भवति इत्यथर्वणवाक्यं। ब्रह्माध्यावरणं विद्यान् बिभेति कदाचनेति यो दुर्वान् कुरैर्जति स वैष्णवोपमो भवति। यो लाजैर्जति स यशोवान् भवति स मेधावान् भवति। यो मोदकसहस्रेण यजति स वाञ्छितफलं प्राप्नोति। यः सायसमृद्धिर्यजति स सर्वं लभते स सर्वं लभते। अष्टो ब्राह्मणान् सम्यक् ग्रहयित्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्यां प्रतिमा सन्निधो वा जपत्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते। स सर्वविद्वति स सर्वविद्वति य एवं वेद इत्युपनिषत्। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मसि नित्यं ऋतं वच्मि सत्यं वच्मि औ त्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोद्धरातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वं आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वं तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्यपदानि त्वं गुणात्रयातीतः त्वं वस्तात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोहं प्रणादिं पूर्वमुच्चार्य वर्णादिस्तदन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तुमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारचायन्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं
संहिता संधिः शेषा गणेशविद्या गणकऋषिः निश्चय गायन्ति छन्दः गणपतिर्देवता। ॐ गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशं कुसुमधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगिं योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः। एतत् अथर्वशीर्षं योधिते स ब्रह्मा भूयाय कल्पते स सर्वविघ्नैर्बाध्यते स सर्वत्र सुखमेधते स पञ्चमहापापात् प्रमुच्यते। सायं धियानो दिवसकृतं पापं नाश्यति प्रातर्धियानो रात्रिकृतं पापं नाश्यति। सायं प्रातः प्रयुज्यानो पापो पापो भवति सर्वत्राधियानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षं शिष्याय न देयं यो यदि मोहादास्यति स पापीयान् भवति। सहस्रावर्तनाद्यं यं काममधीते तं तमनेन साध्येत् अनेन गणपतिं भीषिचयति स वाग्मवी भवति। चतुर्थया मन प्रसन्न जपति स विद्यावान् भवति इत्यथर्वणवाक्यं। ब्रह्माध्यावरणं विद्यान् बिभेति कदाचनेति यो दुर्वान् कुरैर्जति स वैष्णवोपमो भवति। यो लाजैर्जति स यशोवान् भवति स मेधावान् भवति। यो मोदकसहस्रेण यजति स वाञ्छितफलं प्राप्नोति। यः सायसमृद्धिर्यजति स सर्वं लभते स सर्वं लभते। अष्टो ब्राह्मणान् सम्यक् ग्रहयित्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्यां प्रतिमा सन्निधो वा जपत्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते। स सर्वविद्वति स सर्वविद्वति य एवं वेद इत्युपनिषत्। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मसि नित्यं ऋतं वच्मि सत्यं वच्मि औ त्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोद्धरातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्त्व तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्यपदानि त्वं गुणात्रयातीतः त्वं वस्तात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोऽहं प्रणादिं पूर्वमुच्चार्य वर्णादिस्तदन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तु मनुस्वरूपं। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार चायन्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता संधिः शेषा गणेशविद्या गणकऋषिः निश्चय गायन्ति छन्दः गणपतिर्देवता। ॐ गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशं कुसुमधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं
रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स्वयोगिं योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः। एतत् अथर्वशीर्षं योधिते स ब्रह्मा भूयाय कल्पते स सर्वविघ्नैर्बाध्यते स सर्वत्र सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायं धियानो दिवसकृतं पापं नाश्यति प्रातर्धियानो रात्रिकृतं पापं नाश्यति सायं प्रातः प्रयुज्यानो पापो पापो भवति सर्वत्राधियानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षं शिष्याय न देयं यो यदि मोहादास्यति स पापीयान् भवति सहस्रावर्तनाद्यं यं काममधीते तं तमनेन साध्येत् अनेन गणपतिं भीषिचयति स वाग्मवी भवति चतुर्थया मन्प्रसन्न जपति स विद्यावान् भवति इत्यथर्वणवाक्यं ब्रह्माध्यावरणं विद्यान् बिभेति कदाचनेति यो दुर्वान् कुरैर्जति स वैष्णवोपमो भवति यो लाजैर्जति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलं प्राप्नोति यः सायसमृद्धिर्यजति स सर्वं लभते स सर्वं लभते। अष्टो ब्राह्मणान् सम्यक् ग्रहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधो वा जपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद्वति स सर्वविद्वति य एवं वेद इत्युपनिषत्। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मसि नित्यं ऋतं वच्मि सत्यं वच्मि औ त्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोद्धरातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वं आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्व तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्यपदानि त्वं गुणात्रयातीतः त्वं वस्तात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोऽहं प्रणादिं पूर्वमुच्चार्य वर्णादिस्तदन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारचायन्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता संधिः शेषा गणेशविद्या गणकऋषिः निश्चय गायन्ति छन्दः गणपतिर्देवता। ओम गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशं कुसुमधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स्वयोगिं योगिनां वरः। नमो व्रातपतये नमो गणपतये
नमः प्रथमपतये नमस्तेस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः। एतत् अथर्वशीर्षं योधिते स ब्रह्मा भूयाय कल्पते स सर्वविघ्नैर्बाध्यते स सर्वत्र सुखमेधते स पंचमहापापात् प्रमुच्यते। सायं धियानो दिवसकृतं पापं नाश्यति प्रातर्धियानो रात्रिकृतं पापं नाश्यति। सायं प्रातः प्रयुज्यानो पापो पापो भवति सर्वत्राधियानोपविघ्नो भवति। धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षं शिष्याय न देयं यो यदि मोहादास्यति स पापीयान् भवति। सहस्रावर्तनाद्यं यं काममधीते तं तमनेन साध्येत्। अनेन गणपतिं भीषिचयति स वाग्मवी भवति। चतुर्थया मन्प्रसन्न जपति स विद्यावान् भवति। इत्यथर्वणवाक्यं ब्रह्माध्यावरणं विद्यान् बिभेति कदाचनेति। यो दुर्वान् कुरैर्जति स वैष्णवोपमो भवति। यो लाजैर्जति स यशोवान् भवति स मेधावान् भवति। यो मोदकसहस्रेण यजति स वाञ्छितफलं प्राप्नोति। यः सायस्मृतिर्यजति स सर्वं लभते स सर्वं लभते। अष्टो ब्राह्मणान् सम्यक् ग्रहयित्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्यां प्रतिमा सन्निधो वा जपत्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते। स सर्वविद्वति स सर्वविद्वति य एवं वेद इत्युपनिषत्। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि। त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि। त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मसि नित्यं ऋतं वच्मि सत्यं वच्मि। औ त्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोद्धरातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वं आनन्दमयस्त्वं ब्रह्ममयः। त्वं सच्चिदानन्दादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि। त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्व तिष्ठति। सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः। त्वं चत्वारि वाक्यपदानि। त्वं गुणात्रयातीतः त्वं वस्तात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोऽहं गणादिं पूर्वमुच्चार्य वर्णादिस्तदन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तु मनुस्वरूपं। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार चायन्त्यरूपं बिन्दुरुत्तररूपं। नादः सन्धानं संहिता सन्धिः शेषा गणेशविद्या गणऋषिः निश्चय गायन्ति छन्दः गणपतिर्देवता। ओम गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशं कुसुमधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगिं योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्तेस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः। एतत् अथर्वशीर्षं योधिते स ब्रह्मा भूयाय कल्पते स सर्वविघ्नैर्बाध्यते स सर्वत्र सुखमेधते स पंचमहापापात् प्रमुच्यते। सायं धियानो दिवसकृतं
पापं नाश्यति प्रातर्धियानो रात्रिकृतं पापं नाश्यति सायं प्रातः प्रयुज्यानो पापो पापो भवति सर्वत्राधियानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इदम् अथर्वशीर्षं शिष्याय न देयं यो यदि मोहादास्यति स पापीयान् भवति सहस्रावर्तनाद्यं यं काममधीते तं तमनेन साध्येत् अनेन गणपतिं भीषिचयति स वाग्मवी भवति चतुर्थया मन प्रसन्न जपति स विद्यावान् भवति इत्यथर्वणवाक्यं ब्रह्माध्यावरणं विद्यान् बिभेति कदाचनेति यो दुर्वान् कुरेर्जति स वैष्णवोपमो भवति यो लाजेर्जति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलं प्राप्नोति यः सायसमृद्धिर्यजति स सर्वं लभते स सर्वं लभते अष्टो ब्राह्मणान् सम्यक् ग्रहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमा सन्निधो वा जपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद्वति य एवं वेद इत्युपनिषत्। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मसि नित्यं ऋतं वच्मि सत्यं वच्मि औ त्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोद्धरातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वं आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वतिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्यपदानि त्वं गुणात्रयातीतः त्वं वस्तात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोऽहं प्रणादिं पूर्वमुच्चार्य वर्णादिस्तदन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तुमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारचायन्त्यरूपं बिन्दोरुत्तररूपं नादः सन्धानं संहिता सन्धिः शेषा गणेशविद्या गणकऋषिः निश्चय गायन्ति छन्दः गणपतिर्देवता ॐ गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशं कुसुमधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगिं योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः एतत् अथर्वशीर्षं योधिते स ब्रह्मा भूयाय कल्पते स सर्वविघ्नैर्बाध्यते स सर्वत्र सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायं धियानो दिवसकृतं पापं नाश्यति प्रातर्धियानो रात्रिकृतं पापं नाश्यति सायं प्रातः प्रयुज्यानो पापो पापो भवति सर्वत्राधियानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इदम् अथर्वशीर्षं शिष्याय न देयं यो यदि मोहादास्यति स पापीयान् भवति सहस्रावर्तनाद्यं यं काममधीते
तं तमनेन साध्येत् अनेन गणपतिं भीषिचयति स वाग्मवी भवति चतुर्थया मन्प्रसन् जपति स विद्यावान् भवति इत्यथर्वणवाक्यं ब्रह्माध्यावरणं विद्यान् बिभेति कदाचनेति यो दुर्वान् कुरेर्जति स वैष्णवोपमो भवति यो लाजेर्जति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलं प्राप्नोति यः सायस्मृतिर्यजति स सर्वं लभते स सर्वं लभते अष्टो ब्राह्मणान् सम्यक् ग्रहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमा सन्निधो वा जपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद्वति स सर्वविद्वति य एवं वेद इत्युपनिषत्। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मसि नित्यं ऋतं वच्मि सत्यं वच्मि औ त्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोद्धरातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्त्वतिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्यपदानि त्वं गुणात्रयातीतः त्वं वस्तात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोऽहं प्रणादिं पूर्वमुच्चार्य वर्णादिस्तदन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्त्वमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारचायन्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः शेषा गणेशविद्या गणकऋषिः निश्चय गायन्ति छन्दः गणपतिर्देवता ॐ गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशं कुसुमधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगिं योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः। एतत् अथर्वशीर्षं योधिते स ब्रह्मा भूयाय कल्पते स सर्वविघ्नैर्बाध्यते स सर्वत्र सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायं धियानो दिवसकृतं पापं नाश्यति प्रातर्धियानो रात्रिकृतं पापं नाश्यति सायं प्रातः प्रयुज्यानो पापो पापो भवति सर्वत्राधियानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इदम् अथर्वशीर्षं शिष्याय न देयं यो यदि मोहादास्यति स पापीयान् भवति सहस्रावर्तनाद्यं यं काममधीते तं तमनेन साध्येत् अनेन गणपतिं भीषिचयति स वाग्मवी भवति चतुर्थया मन्प्रसन् जपति स विद्यावान् भवति इत्यथर्वणवाक्यं ब्रह्माध्यावरणं विद्यान् बिभेति कदाचनेति यो दुर्वान् कुरेर्जति स वैष्णवोपमो भवति यो लाजेर्जति
स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलं प्राप्नोति यः सायसिमृद्धिर्यजति स सर्वं लभते स सर्वं लभते अष्टो ब्राह्मणान् सम्यक् ग्रहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमा सन्निधो वा जपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद्वति स सर्वविद्वति य एवं वेद इत्युपनिषत्। ओम शांति शांति शांति।